प्रणमामि महोदयः। नमः सर्वेभ्यः। प्रणमामि आचार्य। हम शुरू करते हैं। प्रणमामि महोदय। भवेदारम्भ। आं महोदय। सर्वेभ्यः अस्यां 10-रूप्यकक्षायां नमस्कारः। इदानीम् अस्य 10-रूप्यकवर्गस्य प्रारम्भे अहं मङ्गलाचरणं कर्तुं श्रीमन्तं शुभङ्कर पाण्डे महोदयं निवेदयामि। एषः महोदयः सम्प्रति विनोबा भावे विश्वविद्यालयतः स्नातकोत्तरं कृत्वा सम्प्रति शिक्षाशास्त्री कुर्वन् अस्ति। इदानीं मङ्गलाचरणार्थं निवेदयामि। श्रीगुरुभ्यो नमः। घण्टाशूलहलानि शङ्खमुशले चक्रं धनुष्सायकम् हस्ताक्षैर्दधतीं घनान्तविलसत् शीतांशतुल्यप्रभम् गौरी देहसमुद्भवां त्रिजगताम् आधारभूतां महां पूर्वामात्र सरस्वतीमनुगजे शुम्भादिदैत्यार्दिनीं श्री सरस्वती देवी नमः। धन्यवादः महोदयः। इदानीम् अस्य 10-रूप्यकस्य रहस्योद्घाटनवर्गे अहम् अद्यतनव्याख्यानस्कृते आचार्यान् महोदयान् सादरं प्रार्थयामि। महोदयाः। धन्यवादः। शोभनं मङ्गलाचरणम् अस्तु। दशरूपके 4 प्रकाशाः सन्ति। तत्र प्रकाशत्रयस्य विवेचनम् अस्माभिः कृतम्। प्रथमे प्रकाशे वस्तुतत्त्वस्य विवेचनमस्ति। द्वितीये प्रकाशे पात्रनिरूपणमस्ति अथवा हेतुतत्त्वविवेचनमस्ति। तृतीये प्रकाशे च 10 रूपकाणि यानि सन्ति तेषां विवेचनं चतुर्थः प्रकाशः अस्ति। तत्र रसविवेचनमस्ति। यथा अहं वारं वारम् उक्तवान् अस्मि, एषः विषयः सर्वदैव ध्यातव्यः यत् नाटकानां समीक्षणार्थं त्रयः एव विषयाः मुख्याः भवन्ति। वस्तु, पात्रनिरूपणं, रसश्च। वस्तु नेता वही जानेगा। रसतत्त्व नाट्यशास्त्रं यत् अस्ति तत् नाट्यशास्त्रं काव्यशास्त्रस्यैव अंगभूतं शास्त्रम् अस्ति। शास्त्रस्य विधानः बृहत् अस्ति, परन्तु तत्र नाट्यशास्त्रम् एकमेव तथापि नाट्यशास्त्रस्यैव विवेचनं विस्तरेण कृतमस्ति भरतेन। प्रायः 7,000 श्लोकेषु नाट्यशास्त्रं रचितमस्ति। तथापि नाट्यशास्त्रं काव्यशास्त्रस्यैव अंगभूतं शास्त्रमस्ति। परन्तु
अच्छा नाट्यशास्त्रेऽपि रसस्य महत्वपूर्णं स्थानमस्ति। फोन अतएव रसदृष्ट्या धनञ्जयेन चतुर्थे प्रकाशे रसस्य विवेचनं कृतमस्ति। वस्तुतः प्रायः सर्वेपि काव्यशास्त्रिणः रसस्य निश्चयेन विवेचनं कृतवन्तः सन्ति। भिन्न भिन्न रीत्या तेषां विवेचनं कृतवन्तः सन्ति। धनञ्जयः अपि किञ्चित् भिन्नतया विवेचनं कृतवान् स्यात्। तर्हि तत्र किमस्ति अस्यैव अवलोकनम् अस्माभिः करणीयमिति। तर्हि चतुर्थे प्रकाशे अत्र अस्ति अथेदानीं रसभेदः प्रदर्श्यते विभावैरनुभावैश्च सात्विकैर्व्यभिचारिभिः आनीयमानः स्वाद्यत्वं स्थायी भावो रसः स्मृतः। विभावै अनुभावैश्च सात्विकैः व्यभिचारिभिः आनीयमानः स्वाद्यत्वं स्थायी भावः रसः स्मृतः। स्थायी भाव अत्र वस्तुतः अस्ति किं यत् भारतेनैव रससूत्रं दत्तमस्ति। यद्यपि भारतस्य नाट्यशास्त्रं प्रायः सम्पूर्णं काव्यात्मकम् एव अस्ति, छन्दोमयम् अस्ति, परन्तु मध्ये मध्ये गद्यस्यापि तेन प्रयोगः कृतः। तर्हि तेन गद्यरूपेण रससूत्रं दत्तमस्ति। तस्य रससूत्रम् अतीव महत्वपूर्णम् अभवत्। अग्रे गत्वा अनेके व्याख्याकाराः स्वस्व सिद्धान्तानुसारं विवेचनं कृतवन्तः। तस्य सूत्रस्य व्याख्यां कृतवन्तः। तस्य सूत्रमस्ति, सर्वे जानन्ति भवन्तः, विभावानुभाव व्यभिचारी संयोगात् रस निष्पत्ति। तर्हि अत्र अनेके तु पारिभाषिकाः शब्दाः सन्ति। तर्हि पारिभाषिक शब्दानां विवेचनं तु अस्माभिः क्रियते। तत्र तेषाम् अर्थः कोऽपि निर्धारितः भवति, टेक्निकल टर्म इत्युरूपेण भवति। तर्हि विभाव अनुभाव व्यभिचारी भाव विभावैरनुभावैश्च विभावानुभाव व्यभिचारी संयोगात् रस निष्पत्ति पुनश्च रस। तर्हि अत्र चत्वारि पदानि सन्ति यानि पारिभाषिक शब्दाः कथ्यन्ते। अर्थः कः भवेत् एतदर्थमेव अनेके व्याख्याकाराः भिन्न भिन्न रूपेण स्वसिद्धान्तानां विवेचनं कृतवन्तः। तर्हि तत्र शब्दः अस्ति विभावानुभाव व्यभिचारी संयोगात् रस निष्पत्ति। तर्हि संयोगात् निष्पत्ति द्वयोः पदयोः विवेचनं भिन्न भिन्न रूपेण जनाः कृतवन्तः सन्ति। तत्र वयं जानीमः यत् चत्वारः मुख्याः व्याख्याकाराः सन्ति। तेषु भट्टलोल्लकः अस्ति, शङ्कुकः अस्ति, भट्टनायकः अस्ति, अभिनवगुप्तश्च अस्ति। तत्र भट्टलोल्लकः सः उत्पत्तिवादस्य समर्थकः। निष्पत्ति इत्यस्य अर्थं करोति उत्पत्ति। अत्र मीमांसा दर्शनस्य प्रभावेन प्रभावितः सः अस्ति। तथैव शङ्कुकः कथयति यत् अनुमितिः भवति, निष्पत्तिः अर्थात् अनुमितिः भवति, अनुमानं भवति। सः न्यायदर्शनस्य सिद्धान्तानुसारं विवेचनं करोति।
पट्टनायकः यः अस्ति सः भुक्तिः भवति, भोगः भवति। तत्र भावकत्व भोजकत्व व्यापाररूपेण सः स्वकीयसिद्धान्तानां विवेचनं कृतवान् अस्ति। तत् समेव अभिव्यक्तिवादस्य सिद्धान्तं स्वीकुर्वन्ति। अयमेव सिद्धान्तः सम्प्रति प्राय ये काव्यशास्त्रिणः नाट्यशास्त्रिणः सन्ति ते स्वीकुर्वन्ति। परन्तु अभिनवगुप्तस्य यः सिद्धान्तः अस्ति सः अस्ति एकस्मिन् भिन्ने दर्शने। कोऽपि कथयिष्यति यत् अभिनवगुप्तस्य दर्शनं किमस्ति? प्रत्यभिज्ञादर्शनं। प्रत्यभिज्ञादर्शनस्य नाम अस्ति प्रत्यभिज्ञादर्शनम् इति। काश्मीरी शैव दर्शनमपि उच्यते। वस्तुतः शैव दर्शनस्य अनेके भेदाः सन्ति। तत्र यामुनाचार्यः आगम प्रामाण्ये सः कथयति यत् चत्वारः शैवाः भवन्ति, शैवः बाष्पतः कालामुखः कालदमनश्च। परन्तु एतदतिरिक्तमपि अनेके शैवाः अभवन्। तेषु प्रत्यभिज्ञादर्शनमपि एकं भिन्नम् अस्ति। वीरशैवदर्शनं दक्षिण प्रान्तेषु अस्ति। इत्थम् अनेकानि दर्शनानि अनेकाः सम्प्रदायाः शैवदर्शनस्य सन्ति। तेषु प्रत्यभिज्ञादर्शनम् अस्य अस्ति। प्रत्यभिज्ञादर्शनस्य यदि ज्ञानं न भविष्यति तदा प्रत्यभिज्ञादर्शनस्यैव प्रभावेण एकः हिंदी भाषायां महाकाव्यं रचितवान् अस्ति। कः अस्ति कोऽपि कथयिष्यति? बहु प्रसिद्धं महाकाव्यम् अस्ति अभिज्ञान शाकुन्तलम। अभिज्ञान शाकुन्तलम। नहीं अहं वदामि यत् हिंदी भाषायाम् एकं महाकाव्यम् अस्ति। अहं न जानामि। जयशंकर प्रसादस्य कामायनी कथ्यते यत् यदि वयं प्रत्यभिज्ञादर्शनं न जानीमः तदा कामायनी इत्यस्य ज्ञानं न भविष्यति। तर्हि तत्र कामायनी मध्ये प्रत्यभिज्ञादर्शनमस्ति। प्रत्यभिज्ञादर्शनं किं कथयति? तत्र शैवाद्वैत इति सिद्धान्तः तत्र अस्ति। शिवाद्वैत रूपेण तस्य तत्र विवेचनम् अस्ति। इत्थं भिन्नरूपेण सः आभासवादं स्वीकरोति, विमर्शद्वारा तत्र प्रतिपादनं भवति इत्यादिकम् अस्माकं विश्वविद्यालये अपि अहमपि पटना विश्वविद्यालये पठितवान् आसम्। तत्र सर्वदर्शन संग्रहे प्रत्यभिज्ञादर्शनमपि विवेच्यमस्ति। अस्माभिः प्रत्यभिज्ञादर्शनं पठितमस्ति पटना विश्वविद्यालये एम.ए. कक्षायाम्। अस्तु, सः विषयः प्रतिपाद्यः नास्ति। तर्हि अभिनवगुप्तस्यैव सिद्धान्तः विशेषरूपेण महत्वपूर्णः अस्ति। तेनैव दर्शनेन प्रभावितो भूत्वा एषः अथवा अभिनवगुप्तस्य सिद्धान्तेनैव प्रभावितो भूत्वा काव्यप्रकाशकारः रसविषये कारिकां दत्तवान् अस्ति। कारणान्यथ कार्याणि सहकार्याणि यानि च कारणान्यथ कार्याणि सहकार्याणि यानि च विभावात् अनुभावादिश्च
रत्यादेश कारणान्यत स्थायिनो कार्याणि सहकारीणि यानि च रत्यादेश स्थायिनो लोके तानि चेन्नाट्य काव्ययो विभावा अनुभावा कथ्यन्ते व्यभिचारिणः धारिणा तथा रसता मेति रत्यादि स्थायी भाव विस्मरणं ज्ञायते भवत् इत्थमेव साहित्य दर्पणकारः कथितवान् अस्ति विभावै अनुभावैश्च व्यक्तः संचारिणा तथा रसता मेति रत्यादि स्थायी भाव रसास्मिता तत्र साहित्य दर्पणे विश्वनाथेन उक्तमस्ति अत्र द्वयोः उपरि अभिनवगुप्तस्यैव प्रभावः अस्ति अस्तु तारकान्त शुक्लः अधुना उक्तवान् अहं वक्तुमिच्छामि यत् यथा मया चतुर्णां सिद्धान्तानाम् उल्लेखं कृतवान् अस्मि तद्दृष्ट्या अस्य एकं व्याख्यानं मया अत्र रांची विश्वविद्यालयस्य रेफरेन्सर् कोर्स् मध्ये श्रुतमस्ति सः अस्य विवेचनं बहु सम्यक् रूपेण कृतवान् आसीत् अहम् अनुरोधं करिष्यामि भवत्पक्षतः यत् सः कदापि एतं विषयं स्वीकृत्य कस्मिन्नपि दिवसे सर्वेषां सिद्धान्तानां तुलनात्मक दृष्ट्या विवेचनं करिष्यति इति अग्रे यत् अधुना तु विविधा विषयाः विवेच्य सत्येव तत्र तेषां रससूत्रदृष्ट्या ये विद्वांसः सन्ति तेषां विवेचनम् अत्र न भविष्यति परन्तु अस्य विवेचनं सः कुर्यात् कस्मिन्नपि दिवसे इति अहमपि कथयिष्यामि भवत्पक्षतः सर्वेषां पक्षतः अस्तु पश्चात् कदा भवतु पुनः तत्र चत्वारः एते तु आचार्याः विशेषरूपेण सन्ति परन्तु तदतिरिक्तमपि केचन आचार्याः सन्ति कोऽपि कथयिष्यति भट्टोद्भटः अस्ति भट्टतौतः अस्ति अनेन प्रकारेण एतेपि परन्तु दौर्भाग्यम् अस्माकं यत् कस्यापि ग्रन्थः न प्राप्यते अभिनव गुप्ता एव अभिनव भारत्यां तेषां खण्डनदृष्ट्या उल्लेखं कृतवान् अस्ति अतः एव तेषां विषये वयं जानीमः यत् एते अपि आचार्याः अभवन् इति भवतु एषः विषयः अस्माकं विवेच्य अधुना नास्ति तर्हि रसः कः भवति रसः तु सामान्यरूपेण रस्यते आस्वाद्यते इति रसः यस्य आस्वादनं क्रियते सः रसः भवति तर्हि आस्वादनं तु भोज्यपदार्थानां भवति तर्हि सः तेऽपि रसाः सन्ति अतएव षड्रसाः सन्ति मम्मटः अतएव उक्तवान् अस्ति नियतिकृतनियमरहिताम् आयुधैकमयी मनन्यपरतन्त्राम् अनेन प्रकारेण सः कथयति यत् ब्रह्मणः सृष्टौ षड् एव रसाः सन्ति परन्तु अत्र काव्यकाराणां सृष्टौ नवरसाः भवन्ति इत्थं भारती कविर्जयते इति काव्यप्रकाशस्य मङ्गलाचरणे उक्तमस्ति भवतु अस्तु अधुना रस तर्हि विभावानुभाव व्यभिचारी संयोगात् रस निष्पत्ति अस्य सामान्यम् अर्थं कथयामि यत् विभाव अनुभाव व्यभिचारी भावानां संयोगात् रसस्य निष्पत्ति भवति
परंतु अत्र एकः महत्वपूर्णः शब्दः नास्ति। तस्य शब्दस्य उल्लेखः वयं काव्यप्रकाशस्य कारिकायां प्राप्नुमः अथवा साहित्यदर्पणे अपि प्राप्नुमः। अर्थात् स्थायी भावरसः भवति। रसतामेति रत्यादि स्थायी भावरसः, स्थायी भाव एव रसः भवति। अतएव रसतां प्राप्नोति कः? स्थायी भावः। अधुना भावादयः के सन्ति, एतेषां विवेचनम् अत्र आगमिष्यति। तस्मिन् समये वयम् अस्य विवेचनं कुर्मः। भवतु तर्हि प्रारम्भिके पद्ये किमस्ति? प्रारम्भिकायां कारिकायां विभावैरनुभावैश्च सात्विकै व्यभिचारिभिः आनीयमानः स्वाद्यत्वं स्थायी भावो रसस्मृतः। विभावै तस्य सूत्रस्य व्याख्यानं धनञ्जयेन स्व सिद्धान्तानुसारम् अत्र प्रतिपादितमस्ति। किमस्ति? विभावै अनुभावैश्च सात्विकै व्यभिचारिभिः। विभावै अनुभावै सात्विकै व्यभिचारिभिः। अत्र एकं पदं तेन अधिकं दत्तमस्ति। तत्पदमस्ति सात्विकैः। अस्य उल्लेखः, सात्विक इति शब्दस्य उल्लेखः प्रायः सात्विकाराः न कुर्वन्ति। यद्यपि सात्विकः तु भवत्येव, सात्विकाः भावाः तु भवन्त्येव, परन्तु सात्विक भावानां विवेचनं वस्तुतः भवति सात्विक अभिनय। चत्वारः अभिनया उक्ताः सन्ति। आङ्गिकं, वाचिकम्, आहार्यं, सात्विकं च। तर्हि सात्विक दृष्ट्या अनुभावः अभिनयः भवति। परन्तु अत्र एषः कथयति यत् सात्विक भावाः भवन्ति, सात्विकाः भावाः भवन्ति, परन्तु अन्ये शास्त्रकाराः सात्विक शब्दस्य उल्लेखं न कृतवन्तः सन्ति। स्वयं भरतः अपि तस्य उल्लेखं न कृतवान् अस्ति। सोऽपि कथयति विभावै अनुभावै विभावानुभाव व्यभिचारी संयोगात्, परन्तु एषः कथयति विभावै अनुभावैश्च सात्विकै व्यभिचारिभिः आनीयमानः स्वाद्यत्वम् आनीयमानः स्थायी भावः रसस्मृतः। अत्र आनीयमानः इति यत् पदम् अस्ति, तत् पदम् उत्पाद्यम् अस्ति इति इत्यस्य बोधकरूपेण अस्ति। अर्थात् एषः यथा भट्टः कथयति तथैव एषः अपि इदं सिद्धान्तं स्वीकरोति। एषः अपि मीमांसकवत् एव इत्थं सा कथयति। तर्हि स्थायी भावः स्वाद्यत्वम् आनीयमानः रसः स्मृतः। स्थायी भावः एव यदा स्वाद्यत्वम् आनयनं करोति, स्वाद्यत्वस्य आनयनं करोति, तदा सः स्थायी भावः एव रसः जायते। तत्र किं भवति? एतदर्थमेव उक्तमस्ति यत् विभावै अनुभावै सात्विकै व्यभिचारिभिश्च युक्तो बुद्धः स्थायी भावः स्वाद्यत्वम् आनयति, तदा रसः उत्पद्यते। इत्थं धनञ्जयस्य भवतु। बहु विस्तरेण विवेच्यं नास्ति। अधुना एते शब्दाः आगताः सन्ति। भावानुभाव सात्विक व्यभिचारी चत्वारः शब्दाः सन्ति। तर्हि
ऋतूनामपि विवेचनं धनञ्जयः करिष्यति। तत्र सर्वप्रथमं शब्दः यः अस्ति पदं यदस्ति तदस्ति विभावः। कः भवति विभावः? कः कथयति ध्यायमानतया तत्र विभावो भावपूर्वः आलम्बनोद्दीपनत्व प्रभेदेनैव प्रभेदेन सततः ध्यायमानतया तत्र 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 अर्थात् तत्र सर्वनाम रूपेण अस्ति। अतएव रस दृष्ट्या रसस्य विवेचनक्रमे तत्र अर्थात् रसे ज्ञायमानतया विभावः भावपोषकृत ज्ञायमानतया तस्य ज्ञानं तस्य अनुभवः भवति तद् विषये वयं जानीमः। अतएव विभावः भावपोषकृत भवन्ति, भावस्य पोषणं कुर्वन्ति। भावानां ते पोषणं कुर्वन्ति। पुनश्च एते विभावाः ये भवन्ति ते आलम्बनोद्दीपनत्व प्रभेदेन च विभावाः एव आलम्बन विभाव रूपेण उद्दीपन विभाव रूपेण च विधा भवन्ति। इत्थं धनञ्जयः प्रतिपादयति यत् विभावाः ये भवन्ति ते रसस्य ज्ञापनं कुर्वन्ति ज्ञायमानतया तेषां ज्ञानार्थम् एते विभावाः भावपोषकृत भवन्ति, भावानां पोषणं कुर्वन्ति। इत्थं भावानां यदा ये एते पोषणं कुर्वन्ति तदा एते द्विविधा जायन्ते आलम्बन विभावः उद्दीपन विभावश्च। तत्र धनिकेन दत्तमस्ति भरतस्य सिद्धान्तः। एभ्यश्च सामान्य गुणयोगेन रसा निष्पद्यन्ते। अर्थात् सामान्य गुणयोगेन एभ्यश्च भावादिकानां गुणयोगेन अर्थात् समन्वयेन रसाः निष्पद्यन्ते। तर्हि पुनः एकवारं पश्यामः। ज्ञायमानतया तत्र विभावः भावपोषकृत विभावाः ये भवन्ति ते रसानां ज्ञापनं कुर्वन्ति, रसानां ज्ञानं तेन जायते, पुनश्च ते भावानां पोषणं कुर्वन्ति। अतएव ते आलम्बन विभाव रूपेण उद्दीपन विभाव रूपेण च द्विविधा भवन्ति। अग्रे आलम्बन विभावः के उद्दीपन विभावः के इत्यस्मिन् विषये धनञ्जयः किञ्चित् कथयति। परन्तु एते कथं सन्ति अस्य विवेचनम् अहं पूर्वमपि कृतवान् आसम्, परन्तु पुनः स्मरणार्थं कथयामि यत् आलम्बन विभावः आलम्बनम् अवलम्बनम् अर्थात् अवलम्बनम्। तर्हि द्वयोः मध्ये आलम्बन विभावः भवति। शृङ्गाररसे नायकः नायिकायाः कृते, नायिका नायकस्य कृते च आलम्बन विभावः भवति। वीररसे यः नायकः भवति प्रतिनायकस्य कृते, प्रतिनायकः यः भवति सः नायकस्य कृते च आलम्बन विभावः भवति। यथा रामस्य कृते रावणः, रावणस्य कृते रामः। तर्हि द्वौ अपि
आलम्बन विभागो परस्पर तथैव यदा भयः अस्ति भयानकरसः अस्ति तत्र वयं यदि गच्छामः अकस्मात् वने सिंहः मिलति तर्हि सिंहं दृष्ट्वा वयं भयभीताः भवामः इसमें नट है तर्हि पहले है लगा हुआ। सः आलम्बनभावः भविष्यति इत्थमेव सर्वेषां रसानां मध्ये के कथम आलम्बन विभावः भवन्ति अस्य विवेचनं जायते इसमें कैसे निकले इसमें तथैव उद्दीपन विभावः भवति यः उद्दीप्तं कमपि रसं ये उद्दीपयन्ति ते उद्दीपन विभावः भवन्ति यथा अस्य विवेचनं तुलसीदासेन रामचरितमानसे बहु उत्कृष्टतया कृतमस्ति पुष्पवाटिका प्रसङ्गे पुष्पवाटिकायां द्वे अपि रामः सीता च परस्परं मिलितः तर्हि तयोः मध्ये आलम्बनम् अस्ति परस्परम् एकस्य द्वितीयस्य कृते आलम्बन विभावरूपेण स्तः तत्र स्थितिः अस्ति पुष्पवाटिका अस्ति तत्र सुगन्धे वायुः प्रवहति कोकिलानां कूजनम् अस्ति तर्हि इत्थं ये सन्ति ते उद्दीपन विभावः भवन्ति भविष्यन्ति अत्रैव अहं पूर्वमपि उक्तवान् आसम् परन्तु पुनः कथयामि यत् चिन्तयतु यत् रामः सीतायाः कृते सीता रामस्य कृते आलम्बन विभावः परन्तु चिन्तयतु एकं कल्पनां करोतु यत् दशरथस्य अथवा जनकस्य शवः अस्ति तत्र द्वयोः मेलनं यदि जायते तदा किं द्वयोः मध्ये प्रेम आगमिष्यति न आगमिष्यति कथं न आगमिष्यति यतोहि उद्दीपन विभावस्य अभावः अस्ति तर्हि उद्दीपनमपि आवश्यकम् उद्दीप्ति अपि आवश्यकी अस्ति अतएव आलम्बन विभावः अपि अस्ति उद्दीपन विभावः अस्ति इत्थं विभावस्य द्वैविध्यम् अस्ति इति सर्वे स्वीकुर्वन्ति शास्त्रकाराः अत्र धनञ्जयः अपि द्वयोः तत्र विभावस्य द्वैविध्यं प्रतिपादयति भवतु अत्र गान्धीटीका रामीउपाध्यायः अस्ति सः किं कथयति पश्यामि विभाव को निम्न उदाहरण से समझना सरल है किसी शत्रु को देखकर आपको क्रोध उत्पन्न हो गया उसी समय शत्रु ने आंख दिखाई या कुछ अपशब्द कह दिए तो क्रोध और उद्दीप्त हो गया इस वक्तव्य में आप आश्रय हैं क्रोध नामक स्थायी भाव के क्रोध का आलम्बन है शत्रु न सामने आता तो क्रोध होता ही नहीं आलम्बन यानी शत्रु की चेष्टाएं आंख दिखाना या अपशब्द कहना उद्दीपन है क्रोध नामक स्थायी भाव के परंतु क्रोध कस्य स्थायी भाव अस्ति कस्य रसस्य कस्य रसस्य क्रोध स्थायी भाव रौद्र रसस्य वीररसस्य वीररसस्य कः वीररसस्यापि भवितुं शक्यते नहीं शक्यते इति न उत्साहः इति महोदय। रौद्ररसस्य वीररसस्य उत्साहः वीररसस्य बारम्बार एक बार बहु विस्तरेण मया मुद्राराक्षसे कथं वीररसस्य प्रतिपादनमस्ति तस्य विवेचनं कृतवान्
तद्मया सर्वं श्रावितम् अस्ति तथापि विस्मरणं भविष्यति कथं भविष्यति? अहम् उक्तवान् आसम् तत्र यत् उत्साह अत्र स्थायी भावः अस्ति विस्मरणं न भवेत् इत्थम्। तर्हि उत्साहः भवति वीररसस्य स्थायी भावः। भवतु रामचन्द्र जी किञ्चित् कथयितुम् इच्छति किल? न तथा उत्साह एव वदन्। तर्हि परन्तु अत्र क्रोधः यदि आगच्छति तर्हि रौद्ररसस्य मधुरिका महोदया उक्तवती परन्तु उत्साहः कथं विस्मरणे अभवत् अहं स्वीकरोमि। अस्तु, काव्यशास्त्र की पारिभाषिक शब्दावली में आलंबन और उद्दीपन को विभाव कहते हैं। आलंबन और उद्दीपन को विभाव कहते हैं। विभाव का अर्थ होता है बतलाने वाला, ज्ञायमान अभिप्राय मत्र कथयति ऐसा। यत् विभाव का अर्थ होता है बतलाने वाला। भारती जी किंचित वक्तुम् इच्छति? न महोदय न। भवतु। नहीं अत्र आगच्छति ये अनम्यूट् कृतवन्तः सन्ति तेषाम् आगच्छति ये सब। और तस्मिन् समये अहम् उक्तवती क्रोधस्य स्थायी भावः अस्ति रौद्ररस, तस्मिन् समये अनम्यूट् कृतवती। विभाव का अर्थ होता है बतलाने वाला। वह स्थायी भाव या अन्य भावों पर प्रकाश डालकर उन्हें यथायोग्य प्रविष्णुता प्रदान करता है। उदाहरण के लिए आपको भय हो गया, अब देखना है कि वह भय सिंह को देखकर हुआ कि केचुए को देखकर हुआ। यदि सांप को देखकर हुआ तो वह भय स्थायी भाव होकर रस की निष्पत्ति के लिए हो सकता है, अन्यथा यदि केचुए को देखकर हुआ तो वह संचारी भाव मात्र रह जाएगा। इस प्रकार का विशद विवेचन आगे होगा। अस्तु, अधुना तृतीयः अस्ति अनुभावः। अस्ति विभावैः अनुभावैश्च। तर्हि अनुभावः कः? विभावस्य विवेचनम् अभवत्। अधुना अनुभावः कः? अनुभावो विकारस्तु भाव संसूचनात्मकः। भाव संसूचनात्मकः अनुभाव विकारः भवति। भाव अर्थात अत्र भाव इत्यस्य अभिप्रायः स्थायी भाव पुनश्च व्यभिचारी भाव अथवा संचारी भाव ये भवन्ति ते सन्ति भाव। तेषां सूचनार्थं ये विकाराः भवन्ति ते एव अनुभावः। तेषां सूचना ये न भवति, अर्थात स्थायी भावानां संचारी भावानां ये न सूचना जायते, अर्थात ये न स्थायी भावः संचारी भावः वा सूच्यन्ते, ते भवन्ति अनुभावाः। अनुभावाः ये सन्ति ते वस्तुतः विकार रूपेण, अर्थात एतस्मिन् विषये मम्मटेनापि उक्तमस्ति यत् कार्यरूपेण कारणरूपेण सन्ति विभावाः, परन्तु कार्यरूपेण अर्थात कथम अनुभवः भवति अस्य प्रतीतिः येन भवति ते सन्ति अनुभावाः। अत्र उक्तमस्ति नान्दिकायां ऐसा लिखा थी, लोक में किसी सिंह को देखने पर भय होता है। भय स्थायी भाव है। इस भय स्थायी भाव के कारण वह भागता है। भागना अनुभाव है। पलायनम यदि भवति सिंहं दृष्ट्वा भयः भवति। तर्हि सिंहः कः अस्ति? आलम्बन विभावः। तर्हि सिंहं दृष्ट्वा भयः जातः। अब भय कारणात् किं कार्यं जायते? पलायनम्।
तरी भागना अनुभव है, जिसका कारण भय स्थायी भाव है। अभिनय और काव्य में एक दूसरी ही वस्तुतः विपरीत प्रक्रिया होती है। प्रेक्षक अभिनेता के अनुभाव को विभाव में देखकर विभाव के स्थायी भाव को आत्मसात करता है। इस प्रकार अनुभाव स्थायी भाव का कारण हुआ। वस्तुतः अत्र यत् वाक्यं लिखितम् अस्ति तद् विषये स्थायी साधारणीकरणस्य विवेचनं कर्तुं शक्यते। साधारणीकरणद्वारा तस्य ज्ञानं सम्यक् रूपेण भविष्यति। साधारणीकरण प्रक्रिया अपि वस्तुतः तेनैव भट्टनायकेन दत्तमस्ति। भावकत्व बोधकत्व व्यापार प्रसंगे तेन साधारणीकरणस्य प्रतिपादनं कृतमस्ति। साधारणीकरणं कथं भवति, कस्य केन प्रकारेण भवति, अयं विषय अहं तु चिन्तयामि यत् सम्प्रति पर्यन्तम् अनिर्णीतमेव अस्ति। अहं कदापि नगेन्द्र महोदयस्य उल्लेखं कृतवान् आसम्। नगेन्द्रः देहली विश्वविद्यालये हिंदी विभागे अध्यक्षः आसीत्, प्रोफेसर् आसीत्। तत्र तेन साधारणीकरण दृष्ट्या बहु किञ्चित् लिखितमस्ति, परन्तु अधुना पर्यन्तं साधारणीकरणं स्पष्टं न जातमस्ति। भवतु एषः एकः भिन्नः विषयः अस्ति, परन्तु महत्वपूर्णः विषयः अस्ति। भवतु तर्हि अत्र यदुक्तमस्ति अस्मिन् वाक्ये तत्र साधारणीकरण केनापि प्रकारेण परिलक्षितं भवति। सः लिखति, प्रेक्षक अभिनेता के अनुभाव को विभाव में देखकर विभाव के स्थायी भाव को आत्मसात करता है। इस प्रकार अनुभाव स्थायी भाव का कारण हुआ। अनुभाव का उदाहरण ऐसा ददाति पुनः रसोचित अनुभवों के उदाहरण रस विषय विवेचन में मिलेगा अग्रे भविष्य। पूर्वोक्त आश्रय स्थायी भाव का उद्रेक होने पर जो कुछ कार्य करता है या स्थायी भाव के प्रभाव से उसके जो कोई शारीरिक विकार होते हैं वे अनुभाव कहे जाते हैं। शरीरे ये विकार रूपेण उत्पद्यन्ते ते कार्य रूपेण भवन्ति न, अतएव ते अनुभावः कथ्यन्ते। इन्हीं अनुभवों को देखकर प्रकट होता है कि स्थायी भाव प्रभु विष्णु है। प्रभावोत्पादक अस्ति स्थायी भाव अनेनैव ज्ञायते। स्थायी भावादि का ज्ञान कराने के कारण इन्हें भाव संसूचनात्मक कहा जाता है। अनुभावा भाव संसूचनात्मकः कथ्यन्ते। कथम? यतो हि स्थायी भावस्य एते ज्ञानं कारयन्ति। अनेन एते भाव संसूचनात्मकाः भवन्ति अनुभावः। अग्रे अस्ति अनुभावानां कार्यं। तर्हि हेतु कार्यात्मनो सिद्धिस्तयोः संव्यवहारतः। हेतु कार्यात्मनो सिद्धि। हेतु कार्यात्मनो अत्र द्वन्द्व समासः अस्ति। हेतु अकार्यात्मनोश्च तयोः सिद्धि तयोः संव्यवहारतः। तयोः संव्यवहारतः अर्थात विभावानां अनुभावानां व्यवहारतः च तेषां सिद्धि भवति। हेतुरूपेण सन्ति विभावा, कार्यरूपेण सन्ति अनुभावा। तर्हि द्वयोः संव्यवहारतः, द्वयोः व्यवहारः यदा भवति काव्येषु नाटकेषु च अथवा नाटकेषु तदा एतेषां संसिद्धिः भवति। विभावानाम् अनुभावानां च अर्थात तेन द्वारा रसस्य संसिद्धिः जायते।
जायते तरी हेतु कार्यात्मनो सिद्धि तयो संव्यवहारतः हेतु रूपेण विभावा कार्य रूपेण अनुभावा तरी द्वयोः संव्यवहारतः द्वयोः यत् कार्यम् अस्ति ते द्वावपि यदा कार्यं कुरुतः तदा तयोः सिद्धि भवति तेनैव प्रकारेण द्वयोः अर्थात विभावानुभावयोः सिद्धि जायते। अत्र किम् अस्ति लोक व्यवहार में यह प्रत्यक्ष सिद्ध है कि लौकिक रस में विभाव हेतु है और अनुभाव कार्य, अतएव सर्वथा स्पष्ट होने के कारण विभाव और अनुभाव का विशेष लक्षण अनावश्यक ही है। इस बात को इस प्रकार भी समझाया गया है कि विभाव और अनुभाव संसार में प्रत्यक्ष उत्पन्न विभाव और अनुभाव विभावानुभावाश्च संसारे स्पष्टतया परिलक्ष्यन्ते। जीवन यात्रा में ये नित्य आगे पीछे रहते हैं, मुख्य स्वभाव से ही समझ में आ जाते हैं, अतएव इनका पृथक लक्षण नहीं बताया गया है जाएगा। नांदी टीका विभाव स्थायी भाव को जगाने के लिए कारण है और स्थायी भाव के कार्य अनुभाव है। यतो ही तेन उत्पद्यन्ते अतएव कार्य तरी विभाव स्थायी भाव को जगाने के लिए कारण, विभावा स्थायी भावानां जागरणं कुर्वन्ति। स्थायी भावा स्थायी रूपेण सन्ति, परन्तु स्थायी रूपेण तो अस्माकं चेतसि बहवः भावाः विराजन्ते, परन्तु अस्माकं चेतसि हास्य भावः अस्ति। किं सर्वदैव वयं हसामः न, यदा हास्यस्य परिस्थितिः आगच्छति तदा हसामः, तर्हि विभावाः एव तत्र कारणरूपेण भवन्ति। विभावानां कारणात् एव स्थायी भावे ऐसा स्थिति जायते यत् सः स्थायी भावः उपरि आगच्छति। अस्माकं चेतसि हास इति स्थायी भावः सर्वदैव विराजते, परन्तु यदा तादृशी स्थितिः आगच्छति तदा वयं हास्यं कुर्मः। तस्मिन् समये हास रूपी यह स्थायी भावः अस्ति सः हास्य रूपेण आगच्छति। तत्र कारणं किम्? विभावः कारणमस्ति। इदमेव अत्र उक्तमस्ति, विभाव स्थायी भाव को जगाने के लिए कारण है और स्थायी भाव के कार्य परिणामतः उत्पन्न होने वाले अनुभाव है। अनुभावा ये भवन्ति, वयं हास्यं कुर्मः तदा मुखमण्डले भिन्नता आगच्छति, वयं किंचित किंचित भिन्नतया शरीर संचालनम् अंग संचालनं कुर्मः, ते अनुभवाः भवन्ति। अतएव कारण रूपेण विभावाः भवन्ति, पुनः कार्य रूपेण अनुभावाः जायन्ते। अतएव स्थायी भावाः सुप्त रूपेण सन्ति चेतसि, पुनः विभाव द्वारा ते यदा उद्बुद्धाः क्रियन्ते तदा स्थायी भावः आगच्छति, पुनश्च तेन अनुभावानामपि उत्पत्तिः भवति। अतएव अनुभावस्य एकम् इदमपि लक्षणमस्ति, यथा अनुमान इत्यस्य लक्षणमस्ति अनुपश्चात् मानम् अनुमान। मानम् अर्थात् प्रमाण, उपसर्ग दत्तमस्ति, अतएव प्रमाण शब्दं वयं कथयामः, परन्तु मानमपि प्रमाणमेव।
तथैव अनुमान अर्थात मानानन्तरम् अतएव अनुभावस्यापि प्रतिपादनम् इत्थं क्रियते यत् स्थायी भावनाम् अनन्तरमेव अनुभावः जायते अथवा विभावानाम् अनन्तरमेव अनुभावः जायते अतएव एते अनुभावः पूर्वं विभावः आगच्छन्ति आलम्बन विभावः उद्दीपन विभावः आगच्छन्ति तदनन्तरम् एते अनुभावः आगच्छन्ति अतएव अनुभावः अर्थात् अनु पश्चात् भावः अनुभावः भवतु अद्य एतावदेव अधुना अग्रे विषयः अस्ति भावः किमिति अत्र सर्वे तु भाव विभाव अनुभाव स्थायी भाव संचारी भाव व्यभिचारी भाव एते सर्वे सर्वत्र भाव इति शब्दः अस्ति परन्तु सः भाव इति शब्दः कः अस्य प्रतिपादनम् अग्रे भविष्यति तदर्थं भवतु अद्य एतावदेव यदि कोऽपि प्रश्नः स्यात् नमो नमः महोदय अहं पप्पु अस्मि कथयतु अत्र यथा भरतेन उक्तम् अस्ति विभावानुभावव्यभिचारी संयोगादरस निष्पत्तिः तर्हि चतुर्भिः आचार्यैः यद् व्याख्या कृता अस्ति तत्र निष्पत्ति इति शब्दस्य एव तत्र अस्ति भुक्ति वा अन्यथा अनुमिति वा अभिव्यक्ति इत्यादिकं सर्वं निष्पत्ति इति शब्दस्य एव अस्ति सत्यम् अहं तु उक्तवान् एव भवतामेव गुरुः यः अस्ति तारकान्त शुक्लः तस्य एकस्मिन् दिवसे अहं एतस्मिन् विषये रेफरेन्सर् कोर्स् मध्ये भाषणं श्रुतवान् अस्मि सः बहु सम्यक्तया एतस्मिन् विषये विवेचनं कृतवान् अस्ति अत एव सः कस्मिन्नपि दिवसे अस्य विवेचनं करिष्यति अस्तु महोदय भवान् अनुरोधं करिष्यति आं महोदय आं महोदय भवतः गुरुः अस्ति भवतः साक्षात् तर्हि कस्मिन्नपि दिवसे अधुना श्वः एव परश्वः एव न कथयामि कदापि तस्य प्रतिपादनम् एतस्मिन् विषये भवेत् पुनश्च अन्ये अपि ये सन्ति तेपि यदि किञ्चित् अस्मिन् विषये वक्तुकामाः सन्ति ते वदन्तु इति अहं कदापि इत्थं न कथयामि यत् 10 रूपक कक्षा अस्ति अरे 10 रूपकस्य कार्यक्रमः अस्ति भवानपि तथैव पप्पु महोदय सर्वदैव इत्थमेव कथयति तस्य रहस्योद्घाटनम् अस्ति अत एव रहस्योद्घाटनं कोऽपि अन्यः अपि कर्तुं शक्नोति आवश्यकं नास्ति यत् अहमेव केवलं करोमि इति अस्तु आं महोदय भवतु अन्य कोऽपि वस्तुतः बहु महत्वपूर्णः यः एषः विषयः अधुना प्रचलति रसतत्त्वमेव तु अतीव पूर्णम् अस्ति ज्ञान ज्ञायमानतया इति शब्दस्य सम्यक् रूपेण न ज्ञायमानतया अर्थात तेनैव वयं ज्ञानं कुर्मः विभावेनैव वयं स्थायी भावस्य ज्ञानं कुर्मः यदि विभावाः न भविष्यन्ति अहं उक्तवान् यत् स्थायी भावः तु चेतसि मनसि स्थायी रूपेण अस्ति रामस्य हृदये रतिरूपः स्थायी भावः अस्ति सीतायाः हृदये रतिरूपः स्थायी भावः अस्ति परन्तु यद् आलम्बन रूपेण द्वयोः मेलनं भवति विभावस्यापि आवश्यकता तथैव भवति उद्दीपन विभावः अपि यदि सम्यक् नास्ति तदापि रतिः
नैव उत्पद्यते। अतएव रामस्य हृदि सीतायाः हृदि च यः रतिभावः उत्पद्यते तत्र आलम्बनमपि अस्ति। यदि रावणं सा पश्यति अथवा कमपि राक्षसं यदि सा पश्यति तदा तस्य मनसि रतिभावः आगमिष्यति किं? न आगमिष्यति। न तथैव उक्तवान् यदि दशरथस्य शवः अस्ति अथवा जनकस्य शवः अस्ति तस्मिन् समये द्वयोः मध्ये किं रतिभावः उत्पद्यते? न उत्पद्यते। अतएव ज्ञायमानतया एते विभावाः ये भवन्ति ते ज्ञापयन्ति। स्थायी भावं ते ज्ञापयन्ति यत् तेनैव एषः स्थायी भावः रसस्य रूपेण परिवर्तितः जायते। स्पष्टमस्ति? महोदय, यदा रामायणे शूर्पणखा आगत्य लक्ष्मणं रामं च इति कथयति, तत्र वदति यत् अहं भवता सह विवाहं कर्तुम् इच्छामि, किन्तु ते न कर्तुम् इच्छन्ति, ते न वदन्ति, अतः तत्र रतिभावः तु उभयोर्मध्ये नास्ति। तत्र भिन्ना स्थितिः अस्ति। तत्र रामः लक्ष्मणश्च द्वौपि पूर्वं सा राम पार्श्वे गतवती, तदनन्तरं सा लक्ष्मण पार्श्वे गतवती। रामः उक्तवान् यत्तु अहं पूर्वमेव विवाहितोऽस्मि, मम पत्नी अत्र सीता अस्ति, अतएव ये सङ्गः एव न आगच्छति। पुनः लक्ष्मण पार्श्वे प्रेषितवान्। लक्ष्मणः दृष्टवान् यत् एषा राम पार्श्वे पूर्वं गतवती आसीत्, पुनः मम पार्श्वे आगतवती, तर्हि अत्र शृङ्गारः नास्ति, अत्र शृङ्गारभासः भवितुमर्हति, परन्तु शृङ्गारः भवितुम् अतएव रतिभावः तस्यां परन्तु रामस्य मनसि लक्ष्मणस्य मते यतोहि आलम्बन रूपेण तेषां कृते द्वयोः कृते, रामस्य कृते लक्ष्मणस्य कृते च द्वयोः कृते एषा आलम्बन विभाग रूपेण नास्ति। शूर्पणखायाः कृते राम अथवा लक्ष्मण आलम्बन विभागः अस्ति, परन्तु आलम्बन विभागः एक पक्षतः अस्ति, तर्हि आलम्बन विभागः न भविष्यति। तर्हि तत्र स्थितिः भिन्ना अस्ति। तत्र तु रसः न उत्पद्यते यतोहि रसः कथम् उत्पद्यते? रसः तु न भविष्यत्येव नहि, यतोहि तत्र आलम्बन विभावः सम्यक् अस्त्येव नहि। आलम्बन विभावः एव नास्ति, उद्दीपन विभावः अनुभावः तु दूरतः न सन्ति। आलम्बन विभावः एव नास्ति अत्र। सर्वप्रथमम् आलम्बन विभावः एव भवेत्, तदनन्तरम् अन्ये भवन्ति। उद्दीपन विभावस्यापि आवश्यकता तदनन्तरं भवति। तर्हि तत्र महोदय कः रसः भवितुम् अर्हति? रसः एव नास्ति, रसाभासः अस्ति तत्र। रसः भवितुमर्हति। अस्तु एतस्मिन् महोदय। विषये काव्यशास्त्रकाराः भिन्न भिन्न रूपेण उक्तवन्तः सन्ति। तत्र रसाभासः अपि भवति, भावाभासः अपि भवति, भावसबलता, भावप्रसन्नता इत्यादि रूपेण नाहं तस्मिन् विषये विस्तरेण जानामि। अस्तु महोदय। तत्र बहु भावाभासः अपि भवति। अत्र वस्तुतः भावाभासः एव, रसाभासः अपि नास्ति, भावः एव नास्ति। भावः अर्थात् भावस्यैव रूपमस्ति विभावः, तर्हि भावस्य अभावः, भावाभासः अस्ति, यतोहि विभावः एव नास्ति, तर्हि रसस्तु बहु दूरतः अस्ति। अतएव रसाभासः अपि नास्ति, अत्र भावाभासः अस्ति। आं महोदय। परन्तु मया कदापि एतस्मिन् विषये चिन्तितं नासीत्। भवतु अन्यः कोऽपि? तर्हि शान्तिपाठः भवेत्।
आं महोदय शुभंकर पांडे महोदय श्रीमन्तः शुभंकर पांडे महोदय ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्तिः नमो नमः महोदय। नमः सर्वेभ्यः नमः प्रणमामि श्वः महोदय मिलामः। प्रणमामि आचार्य। नमो नमः महोदय।